प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तयवसिद्ध्यर्थसिद्ध्यर्थं पूजतो यासुरासुरे सर्वविघ्नहर तस्मै गणाधिपते नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरणे त्र्यम्बके गौरी नारायणे नमोस्तुते। सर्वदा सर्वकारेषु नास्ति तेषाममङ्गलं येषां हृदयस्थो भगवान् मङ्गलायस्तनो हरे तदेव लग्नं सुन्दरं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते जय गिरिगस्नामे वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकारेषु सर्वदा विनायकं कुरु भानो ब्रह्मा विष्णु महेश्वरा सरस्वती प्रणम्यादौ सर्वकार्यादिसिद्धये रिद्धिसिद्धिशयिताय श्रीमन् महागणाधिपतये नमः। संकल्पः विष्णवे नमः विष्णवे नमः विष्णवे नमः विष्णोर्विष्णोर्विष्णुः नमः परमात्मने। श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञा प्रवर्तमानस्य ब्रह्मणो निगुत्य प्राराधे विष्णुपदे श्रीशुवितवराहकल्पे वैवस्वतमन्त्रे अष्टाविंशतितमे युगे कलियुगे कलिप्रथम चरणे भूर्लोके कम्बद्वीपे भारतखण्डे भारतवर्षे आर्याः प्रत्येकदेशान्तर्गतः अद्यः हिमालयराज्यान्तर्गतः तन्मध्ये गुरुग्रामस्य राजीवनगरस्य च उत्थानशिवदेवालयसन्निधौ विक्रमशके बौद्धावतारे षष्ठे संवत्सराणां मध्ये वर्तमाने कालयुक्तनाम्ने संवत्सरे रविदेवता दक्षिणायने दक्षिणगोले महामाङ्गल्यप्रथमाशोत्तमे मासे वर्षा ऋतुः श्रावणमासे शुभे कृष्णे पक्षे अद्यः महापर्वण्याममावास्यां शुभपुण्यवस्थितो वासरस्तु अस्मिन् वर्तमाने पुष्यनाम्ने नक्षत्रे सिद्धियोगे आदित्यवासरान्वितायामस्मिन् वर्तमाने कर्कराशिस्थिते श्रीचन्द्रे कर्कस्थिते श्रीसूर्ये अन्येषु भौमादिग्रहेषु यथा यथा राशिस्थानेस्तेषु शतसेवं ग्रह गुणगणविशेषेण विशिष्टायां वेलायां शुभपुण्यवस्थितौ गोत्रः अमुकगोत्रोत्पन्नकस्य नामः अमुकनाम्नोपनन्दः सपत्निकोऽहं सपरिवारसहितोऽहं मम आत्मना सुकृतिस्मृतिपुराणोत्तपुण्यफलप्राप्त्यर्थम् आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थम् अप्राप्तलक्ष्मी प्राप्त्यर्थं प्राप्तलक्ष्म्याः चिरकालपर्यन्तसंरक्षणार्थं लोके वा राजसभायां सर्वत्र यशविजयलाभादिप्राप्त्यर्थम् आदिदैविकादिभौतिक आध्यात्मिक त्रिविधोतापप्रसन्नार्थं धर्मार्थः काममोक्ष तत्रैविकपुरुषार्थ संसिद्ध्यर्थम् आदित्यादि नवग्रहाणामनुकूलता संसिद्ध्यर्थम् इंद्रादिगस्तिक्पालाः सुप्रसन्नार्थम् इष्टदेवता कुलदेवता पितृदेवता प्रसन्नता सिद्ध्यर्थं यजमानस्य साङ्गोपाङ्गफलप्राप्त्यर्थं भगवते शाम्ब सदाशिव महामृत्युञ्जरत्रदेवता प्रसन्नता सिद्ध्यर्थं यजमानस्य साङ्गोपाङ्गफलप्राप्त्यर्थं कृतस्य विशेषतः अद्यदिवसः प्रारभ्यः श्रीशिवमहापुराणपारायणाकर्मणः साङ्गता सिद्ध्यर्थं तत्सम्पूर्णफलप्राप्त्यर्थं कृतस्य अद्यदिवसः प्रथमतः गौरी गणेशान्विकयो देवः पूजनपूर्वकैः ओङ्कारब्रह्मविष्णुदेवता पूजनं वरुणदेवता पूजनं भगवती महालक्ष्मीदेव्याः पूजनं षोडशमातृकादेव्यानां पूजनमादित्यादि नवग्रहाणां पूजनम् एकलिङ्गतो भद्रमण्डलस्य सर्वे देवी देवतानां पूजनपूर्वकैः श्रीगुरुचरणपूजनं च अहं करिष्ये वयं करिष्यामहे जाग्रतो दूरमलैति देवं तदुष्णशतदेवैति दूरङ्गमं ज्योतिभान्योतिकल्पनिवे मनः शिवसङ्कल्पमस्तु सङ्कल्पसिद्धिरस्तु नमो गणेभ्यो गणपतिविष्णवो नमो नमो गणातेभ्यो गणाधिपतिविष्णवो नमो नमो गृषेभ्यो गृषपतिविष्णवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमः अम्बे अम्बिकां बालिके नमानयति कश्चन सरस्वत्यसुखः सुभद्रिकां कां प्रियवासिनीं गौरी गणेशाम्बिकाभ्यां नमः ध्यायामि ध्यानार्थे आसनार्थे पुष्पाणि समर्पयामि स्नानाम् ओम एतानि पादयोपाभ्यां समर्पयामि हस्तयोर्घ्यं समर्पयामि मुखे आत्मन्यं समर्पयामि सर्वाङ्गे स्नान्यं
जलं समर्पयामि गौरी गणेशाम्बिकाभ्यां नमः पञ्चनद्यः सरस्वतीमपि यन्ति सस्रोतसः सरस्वती च पञ्चधासो देशे भवस्तविता पञ्चामृतस्नानं समर्पयामि आत्मनिवेदनं समर्पयामि सर्वोपचाराटे गन्धाक्षता पुष्पाणि समर्पयामि ओं त्वां गन्धर्वाघनस्वामिन्द्रस्वां बृहस्पतेः त्वमोहदे सोमो राजा बुधवान् च माधवच्चतः अक्षता ससुरो सृष्टा कुङ्कुमाट्टा सुशोभिता मया निवेदिता भक्ता गृहाण परमेश्वर गृहाणायणनायकः गन्धाक्षतपुष्पाणि समर्पयामि माल्यादीनि सुगन्धीनि मालित्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यतां महागणपते नमः गौरी नमः पुष्पं पुष्पमालिकान् समर्पयामि ओपदेः प्रतिमो तद्भक्तुपतेः प्रसोपरिः अस्वा इव सजत्वरेरूढः पारैष्णवः पुष्पं पुष्पमालिकां समर्पयामि गौरी गणेशाम्बिकाभ्यां नमः काण्डात् पुरोहन्ते परुगः परुगस्वरी एवान दुर्वे प्रतनशास्त्रे हतेन च दुर्वाङ्कुरां समर्पयामि नमो बिल्विने च कवचिने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दन्तभ्याय च अनन्याय च बिल्वपत्राणि समर्पयामि नानापरिमलद्रव्याणि मनसा परिकल्पयामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मारुवारुकमिव वन्दनान् मृतोर्मक्षीयमामृतातः सुगन्धितैलं समर्पयामि धूपो दीपः चन्द्रमा मनसो जातचक्षुः सूर्यो जायत श्रोत्रागायश्च प्राणश्च मुखादग्निर्जायतः धूपं दीपं सन्दर्शयामि हस्तप्रक्षालनं महानैवेद्यम् ॐ नाभ्या आसीदन्तरिक्षगो शेषणौ दौः क्षमावर्तरामदिभ्यां मृदिशः श्रोत्रादधालोकान् कल्पयन्तः तदीयं वस्तु गोविन्दादुक्तमेव समर्पये गृह्णानसम्मुखो भूत्वा प्रसीद परमेश्वरः प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा समानाय स्वाहा उदानाय स्वाहा करब्रह्मणे नमः मध्ये मध्ये वक्त्रापोषणमस्तप्रक्षालनं मुखप्रक्षालनं जलं समर्पयामि परोद्वर्तनाते चन्दनं समर्पयामि फलं समर्पयामि ताम्बूलद्रव्यदक्षिणां समर्पयामि नमस्करोमि मन्त्रपुष्पाञ्जलिः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् कात्यायनी च विद्महे कन्याकुमारी च धीमहि तन्नो गौरी प्रचोदयात् मन्त्रपुष्पाञ्जलि समर्पयामि रक्ष रक्ष गणारक्ष रक्ष त्रैलोकरक्षक भक्तानां भद्रता त्राता भववारणवा दैवादिकृता सिन्धो क्षणपातुकः प्रभो वरदस्तं परं देहे वाञ्छितं वाञ्छितादुता अनेन सफलारिकेण सफलो अस्तु सदा मम विघ्नहर्ता श्रीगणेशाय नमः विशेषार्घ्यं समर्पयामि प्रार्थयिता विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगत्थिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते वैष्णवे शक्तिरनन्तप्रिया विष्णुस्तवेदं परमाशिवाय सम्मोहितं देवि समस्तमेत तं वै प्रसन्ना भयोमक्तहेतु प्रार्थना नमामि नमस्करोमि अनेन कृतेन पूजनेन गौरी गणेशाम्बिकयोः प्रियन्तां नमः ओंकारमिन्द्रसंयुक्तं नित्यं ध्यायन्ति योगिनः।